దేవతను కులదేవతను ప్రార్థన చేయండి. எல்லாரும் தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. உங்களுடைய ஆச்சாரியனை குலதேவதையை பிரார்த்தனை பண்ணுங்கோ. ஓம் அஸ்மத் குருப்யோ நமஹ, அஸ்மத் பரமகுருப்யோ நமஹ, அஸ்மத் பரமேஷ்டி குருப்யோ நமஹ, அஸ்மத் சர்வகுருப்யோ நமஹ, శ్రీ వాసుదేవాది గురుభ్యో నమః. అందరూ సంకల్ప ముద్రలో కూర్చోండి. எல்லாரும் சங்கல்ப முத்திரையில உக்காந்துக்கோங்கோ. எல்லாரும் సంకల్ప ముద్రలో ఉకాందుకోంగో. అందరూ సంకల్ప ముద్రలో కూర్చోండి. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. యస్యద్విరదవక్త్రాద్యాః పారిషద్యాః పరస్సతం విఘ్నం నిఘ్నంతి సతతం విష్వక్సేనం తమాశ్రయే. వందే లక్ష్మీపతిం దేవం శంఖచక్ర గదాధరం విద్యామూర్తిం హయగ్రీవం శబ్దార్థజ్ఞానలబ్ధయే. అమృతాత్మా తమేగాభం అమృతాహరణం విభుం శ్రీపాంచరాత్ర ఆగమాచార్యం వందే వైకుంఠభూపతిం. అందరూ మీ యొక్క గోత్రములు, నామధేయ నక్షత్రము, మీ కుటుంబంలోని సభ్యుల యొక్క నామధేయ నక్షత్రము మనసులో ఒకసారి సంకల్పాన్ని చేయండి. సంకల్ప విధానం తెలిసిన వారు సంకల్పాన్ని చేయండి. సంకల్ప విధానం రానివారు అమ్మవారిని స్వామివారిని ప్రార్థన చేయండి. எல்லாரும் உங்களுடைய கோத்திரம், நாமதேய நட்சத்திரம், குடும்பத்தில் எல்லாருடைய நாமதேய நட்சத்திரம் மனசுல ஒரு வாட்டி சங்கல்பம் பண்ணுங்கோ. சங்கல்ப விதானம் தெரிஞ்சவா சங்கல்பத்தை பண்ணுங்கோ. சங்கல்ப விதானம் தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ. சர்வேஷாம் பக்தஜனானாம் க்ஷேமஸ்தைரிய விஜய வீரிய அபய ஆயுராரோக்ய ஐஸ்வர்ய அபிவிருத்தியர்த்தம் தர்மார்த்த காமியமோக்ஷ சதுர்வித பலபுருஷார்த்த சித்தியர்த்தம் மனோவாஞ்சதா ஃபலசித்தியர்த்தம் ராஜத்வாரே சர்வகாரிய அனுகூலதா சித்தியர்த்தம் ஆரோக்ய திருடகாத்திர வஜ்ரசரீராபிவிருத்தியர்த்தம் லோகக்ஷேமார்த்தம் ஸ்ரீ பத்மாவதி ஸ்ரீனிவாச கிருபாகடாட்ச சித்தியர்த்தம் கல்யாண மகோத்சவம் ஆச்சாரிய முகேன அத்ய கரிஷ்யே. சர்வம் ஸ்ரீ அலமேல் மங்கா சமேத வெங்கடேஷார்ப்பணமஸ்து. கோவிந்தா. ఓం నమో భగవత్యై కమలసుందర్యై నమో నమః. శుభోదయం. సుఖాన్ని ఇచ్చేటువంటి చక్కని శ్రీ క్రోధినామ సంవత్సరం, దక్షిణాయనం, వర్ష ఋతువు, శ్రావణమాసం, కృష్ణపక్షంలో చక్కగా ఏకాదశి తిథిపూర్వకంగా సాగుతూ ఉండేటువంటి బృహస్పతి వాసరం అనబడేటువంటి గురువారం నాడు అదిగో అద్భుతమైనటువంటి శక్తి క్షేత్రంగా భగవానుడు పరమాత్మ యొక్క మంత్రశక్తి స్థానంగా ప్రకాశించేటువంటి తిరుచుకనూరు క్షేత్రస్థానంలో అమ్మవారు కమలసుందరిగా కమలాలయ కమలోద్భవ కమలముఖి కమలనాభప్రియ అని అనేక విధాలుగా కీర్తించబడుతూ ఉండేటువంటి ఆ దివ్యమూర్తి పద్మావతి మాతృమూర్తి తమ యొక్క చక్కని నిత్య తిరుకల్యాణోత్సవ విశేషాన్ని పాంచరాత్ర ఆగమ విధానాన్ని అనుసరించి చక్కగా నిర్వర్తించుకుంటూ సమస్త భక్తులను కూడా అనుగ్రహిస్తూ ఆశీర్వదిస్తూ ఉన్నటువంటి చక్కని శుభ సమయం. అమ్మవారు అదిగో అందమైనటువంటి తమ యొక్క కనుకొలకల నుంచి జాలువారుతూ ఉండేటువంటి కరుణారస దృష్టితో చక్కగా ఆనందాన్ని ఆనందలబ్ధిని కలిగిస్తూ ఉన్నటువంటి చక్కని సమయం. అమ్మా, మీకు నమస్సుమాంజలులు అంటూ అనేక విధాలైనటువంటి కామనలతో వచ్చినటువంటి భక్తులు అమ్మవారిని ఎదురుగుండా దర్శిస్తూ అమ్మవారి పక్కననే సాక్షీభూతంగా ఉన్నటువంటి సప్తగిరి సుందర సార్వభౌముని యొక్క ఆశీస్సులను ప్రార్థిస్తూ అమ్మవారిని ఆరాధిస్తున్నటువంటి చక్కని సందర్భంలో అదిగో వేదమంత్ర విశేషాలు ఒకవైపు ఘోషిస్తూ ఉండగా మంగళతూర్య నాదాలతో ఆ దివ్యమైనటువంటి భగవానుని యొక్క కళ్యాణాన్ని దర్శిస్తూ అమ్మవారు భగవానుని యొక్క ఆ కరుణను చక్కగా వారు కోరుతూ ఉన్నారు. అమ్మా దివ్యమూర్తి విష్ణుపత్ని జగన్మాత, మీకు నమస్సుమాంజలులు అంటూ ఆ తల్లిని ప్రార్థిస్తూ అంటూ ఉన్నారు. అమ్మా శ్రీ శృంగారైక దేవీ విధిముఖ సుమన కోటి కోటీర జాగ్రద్రత్న జ్యోత్స్నా ప్రసార ప్రకటిత చరణం భోజ నీరాజితార్చాం గీర్వాణస్త్రైణ వాణీ పరిఫణిత మహాకీర్తి సౌభాగ్య భాగ్యాం హేళా నిర్దగ్ధ దైన్య శ్రమ విషమ మహారణ్యగణ్యాం నమామి. అమ్మా, మీకు నమస్సుమాంజలులంటూ వేద మంత్రాలతో అదిగో అమ్మవారి కళ్యాణం దర్శిద్దాం. గోవింద. यत्ते पवित्रमर्चिषि ब्रह्मतेन पुनीमहे पवित्रेण सवेन च ऐष देवी पुनति देव्यागात् मदन्तस्सधमाद्येषु वैश्वानरो रश्मिभिर्मा पुनातो या वा पृथिवी पयसापयोभिः बृहद्भिः अग्ने दक्षैः पुनाहिमां तेनापो दिव्यङ्गसः इदं ब्रह्म पुनीमहे ऋषिभिः रसं सदितं मातरिश्वना ऋषिभिः रसं क्षीरकं सर्पिर्मधोदकं सुदुघाहि पयस्वतीः ब्राह्मणे समृतकं हितं लोकमथो अमं देवीर्देवैः समाभृताः सुदुघाहि घृतश्च्युतः ब्राह्मणे समृतकं हितं आत्मानं पुनते सदा पावमान्यः पुनन्तु मां सदाद्यामगं हिरण्मयं सोदं ब्रह्म पुनीमहे सोमस्वस्य वरुणः समीच्या जातवेदा मोर्जयन्त्या पुनातो संयोरावृणीमहे यज्ञपतये स्वस्तिर्मानुषेभ्यः सन्नो अस्तद्विपदे। ओम शांति शांति शांति। देवासाया प्रथमाव्योच्छति वौच्यते अन्तः चलति प्रविष्टे प्राविष्टाः वधूः जजानानवगदति नवागते तयः एनं एनाहं महिमानः सृजन्ते छन्दस्वती इति रसापेपिशाने इति समानं योनिम् अन्विति सञ्चरन्ति इति चरन्ति सूर्यपत्नी इति सूर्यविति प्रजानति इति प्रजानति केतं कृण्वाने इति अजरे इति भूरिरेतसेति भूरिरेतसारदस्य पन्थाम् अन्विति तिस्रः येति अगुहोरयः घर्मासः अन्विति ज्योतिषा येति अगुहो प्रजामिति प्राजाम् एका रक्षति ऊर्जम् एका रथम् एका रक्षति देवयूनामिति देवा यूनां चतुष्टोमैति चतुः अभवत् या तुरीया यज्ञस्य भक्तौ ऋषयः भवन्ति गायत्रीं पृष्ठभं जगति अनुष्टुभमित्यनोस्तुभं बृहते अर्कं जानाः स्वायेति अभरण्ये इदं पञ्चभिरिति पञ्चभिः धाताविति दधौ इदं यत् तासां स्वसृः अजनयत् पञ्च पञ्चेति पञ्च तासां भूयन्ति प्रयवेणेति प्रायवेण पञ्च रूपाणि कर्तवः वसानाः त्रिगंसत् संसारः उपेति यन्ति निष्कृतमिति निःकृतम् समानं केतं प्रतिमुञ्चमाना इति प्रतिमुञ्चमानाः ऋतून् तन्वते कवयः प्रजानतीरिति प्रजानतीः मध्ये छन्दस इति मध्ये छन्दसः परिदीयन्ते भास्वतीः ज्योतिष्मती प्रतीति मुञ्चते नभः रात्री देवी सूर्यस्य प्रदानि वीति पश्यन्ति वसवः जायमाना नानारूपा इति नानारूपाः मातुः अस्याः उपस्थ इत्युपस्थे एकाष्टकेत्येक अष्टका अपसादप्यमाना जजान गर्भं महिमानं तेन दस्यून् वीति असहन्त देवाः अन्ता असुराणाम् अभवत् शचीभिरिति शचीभिः अनानुजामित्यनानुजाम् अनुजामित्यनुजां माम् अगष्टा सत्यं वदन्ति अन्विति इच्छे एतद् भूयासम् अस्य सुमतामिति सुमतो यथा यूयम् अन्यावः अन्याम् अतिथि मा प्रेति अभूत् मम सुमतामिति सुमतौ विश्ववेदा इति विश्ववेदाः आष्टप्रतिष्ठामिति प्रतिष्ठाम् अविदते हि गाथा भूयासम् अस्य सुमतामिति सुमतौ यथा यूयम् अन्यावः अन्याम् अदिति मा प्रेति युक्ता पञ्चाव्यष्टिरिति वक्तिः अन्विति गां पञ्चनां नेमिति पञ्चानां नेमृतवः अन्विति पञ्च पञ्चादशः पञ्चदशेनेति पञ्चादशेन कृत्वाः समानमोर्ध्निः अभीति लोकम् एकं ऋतस्य गर्भः प्रथमा योषुषीति विओषुषी अपाम् एका महिमानं विभक्ति सूर्यस्य एका सरति निष्कृतेष्विति कृतेषु घर्मस्य एका सविता एकां निधि यच्छति या प्रथमा व्योच्छति वियोच्छति सा धेनुः अभवत् यमे सा नः पयस्वती उत्तरामुत्तरामित्युत्तराम् उत्तरां समां शुक्रऋषभेति शुक्रऋषभा ज्योतिषा एति अगात् विश्वरूपेति विश्वा रूपाः सबलीः अग्निकेतुरित्यग्निकेतुः समानम् अर्थं सुपश्यमानेति सु अपश्यमाना बिभ्रति जरा अजरे उषः एति अगाः ऋतूनाम्। पत्नी प्रथमा इयं येति अगात् अह्नां नेत्री जनित्री प्रजानामिति प्रजनाः एका सती बहुधेति बहुधा उषावीति उच्छसि अजीर्णा त्वं जनयसि सर्वम् अन्यत् अग्ने जातानि प्रीति नुदानः सपत्नानि प्रतीति अजातानि जातवेदकिति जातवेदः नुदस्वास्मै दिनिः सुमना इति सोमनाः अहेडन्ने तव स्यां शर्मन्ने त्रिवरोषैति त्रिवरोषः उद्भिदिद्युतुर्भिदे सहसा जातानि प्रीति नुदानः सपत्नानि प्रतीति अजातानि जातवेद इति जातवेदः तस्मादीति नः ब्रूहि सुमनस्यमान इति सोमनस्यमानः वयं स्याम केति नुदानः सपत्नानि चतुश्चत्वारिपुंस इति चतुश्चत्वारिपुंसः सोमः वत्सः द्रविणं षोडशः सोमः ओजः द्रविणं पृथिव्याः पुरीषम् असि अप्सः नाम एव छन्दः परिवः छन्दः शम्भोरिति शम्भोः छन्दः परिभोरिति परिभोः छन्दः आच्छते छन्दः मनः छन्दः व्यजः छन्दः सिन्धुः छन्दः समुद्रं छन्दः सलिलं संज्ञः संयदिति संयत् छन्दः वियदिति वियत् छन्दः बृहत् छन्दः विवध इति विवद रथन्तरमिति रथान्तरं छन्दः निकायकिति निकायः छन्दः विवध इति विवधः छन्दः गिरः छन्दः भ्रजः छन्दः षष्टुमिति षष्टुप् छन्दः अनुष्टुपित्यनुष्टुप् छन्दः ककुत् छन्दः त्रिककुदिति त्रिककुत् छन्दः काव्यं छन्दः अङ्कुपं छन्दः पदपङ्क्तिरिति पद छन्दः अक्षरपङ्क्तिरित्यक्षरपङ्क्तिः छन्दः विष्टारपङ्क्तिरिति विष्टार छन्दः क्षुरः भृज्वान् छन्दः पृच्छते छन्दः भक्षः छन्दः एवः छन्दः परिवः छन्दः वयः छन्दः वयस्कृतिति वयः कृते छन्दः विशालमिति विशाल छन्दः विस्पर्धा इति विस्पर्धा छन्दः छदिः छन्दः दुरोहणमिति दुः छन्दः तन्द्रं छन्दः अङ्काङ्कं छन्दः अग्निः वृत्राणि जङ्घनते द्रविणस्य मन्यजेति विमन्यजाः समिद्ध इति संयुद्धः शुक्राहुत इत्याहुतः त्वं सोमासि सत्पतिरिति सदेवतिषि त्वं राजा उता वृत्रहेति वृत्राः छन्दः असीकृतो भद्रा ते अग्ने सुनीकेति सो अनीका सुन्द्रयति सान्द्रग घोरस्य ततः विष्णुस्य रुहनायत् ते शोचिः तमसा परन्तानाध्वस्मानः देवः एते धो भद्रां ते अग्ने सहसिन्हे अनेकम् उपाके एते रोचते सूर्यस्य तया चिदरोक्षितं दृशे एते रूपे अन्नौ सायनानेकेन विदत्र इति सो विदत्राः अस्मै इति देवान् आयतिष्ठ इत्यायतिष्ठः स्वस्ति अरब्धः गोपाः उदनः परस्वा इति परः पाः अग्ने द्युमदिति द्युमद उत रेवते दिदिः स्वस्ति नः दिवः अग्ने विश्वायुरिति विश्व आयुः यजथाय देवाय ते श्रीमहे प्रशस्तमिति प्राशस्तं तद् अस्मासु द्रविणां देहि चित्रां यथा होतः मनुषः यजाति देवाः अद्य सुमनानि। सन्ने अग्नेः उषतः अग्निम् ईडे पुरोहितमिति पुरोहितं यज्ञस्य ऋत्विजं होतारं रत्नधातममिति रत्नाधातमं वृषा सोमाजुषानिदिद्यो असि वृषा एव वृषव्रत इति वृषा वृषा धर्माणि दधिषे सान्तपनाः तपनाः इदं हविः मरुतः तदेतुष्टनायुष्माकूतीर्षानस इति ऋष अतसायामहामर्तः वसवः दुर्हृणायुरिति दुर्हृणायो सज्जानि मरुताः जिघागुंसात् द्रुहः वासं प्रतीति सः बलात्तं संवत्सरेणा इति संवत्सरेणाः मरुतः स्वर्गा अर्काः वृक्षया इत्युरोक्षयाः सगणा इति सगणाः मानुषेषु ते अस्मदेवासाने प्रेते मुञ्चन्तु अगंहसः सान्तपना इति सान्तपनाः मादयिष्णवः विप्रीः देवान् उशताय विष्ठा विद्वान् ऋतोन् ऋतुपद इत्यर्थो यजा इह ये दैयाः देभिः अग्ने त्वां होतॄणाम् असि आयजिष्ठ इत्यायजिष्ठः अग्ने यत् अद्य विशाः अध्वरस्य होतः पावका मे त्वां हि यद्वा यजासि महिना प्रीतियते भोः हव्यावहाय विष्ठायाते अश्नवते पोषं एव दिवे दिवैति दिवे दिवे यशसं वीरवत्तममिति गयस्वान इति गयस्वानः अमेव हेत्यमेव वसुविदिति वसुविदे पुष्टिवर्धन इति पुष्टिवर्धनः सुमित्र इति सुमित्रः नः भवा गृहमेधास इति गृहमेधासः एति गता मरुतः मा अपेति भूतना प्रमुञ्चन्त इति प्रमुञ्चन्तः नः अगमसः पूर्वीभिः ते ददासि शरद्भिरिति शरद्भिः मरुतः वयं महोभिर्महाभिः चर्षणीनां चेति बुद्धिया ईरते महागंसि प्रेति नामानि प्रयज्ञव इति प्रयज्ञवः सहस्रियं दम्यं भाग एतां गृहमेधीयमिति गृहमेधीयं मरुतः श्रद्धम् उपेतीयं येति सो दक्षं दोषावस्तोः विस्मति घृताजे उपेति स्वायेनम् अरमतिः वसोयुरिति वसो योः इति अग्नेः वीततमानेति वीततमाने हव्या अजस्रः वक्षि देवतातिमिति देवा अच्छा प्रतीतिनः यें सुरभिणि वियन्तु क्रीडां शब्दाः मारुताम् अनर्वाणं रथे शुभमिति रथे कण्वाः अभिप्रेति अत्यासानाये मरुतः स्वन्तः यक्षदृश इति यक्षदृशः न सुभयन्तार्याः ते हर्म्येष्ठा इति हर्म्ये साः शिशवः न शुभ्राः न प्रक्रीडिन इति प्रक्रीडिनः इति वजहाधाः एति येषामज्वेषु विथुरा इव रेजते भूमिः यामेषु यत् हायुञ्जते ते क्रीडयः धुनयः भ्राजदृष्टय इति भ्राजते दृष्टयः स्वयं महित्वमिति महित्वं पदगन्ता धूतयः उपक्वरेष्वित्युपक्वरेषु यत् अजित्वं ययें वयः इव मरुतः केन। ఓం నమో. పద్మావత్యై నమో నమః. అదిగో దేవదేవుని యొక్క సాహచర్యంతో సమస్త కళ్యాణాలను శుభాలను ఫలితంగా అందించేటువంటి మహాలక్ష్మి మంత్రస్వరూపిణిగా అమ్మ పద్మావతీదేవిగా అద్భుతమైనటువంటి తమ యొక్క కరుణా విశేషాన్ని అందించేటువంటి తల్లి. ఋగ్వేదం, యజుర్వేదం, సామవేదం అనేటువంటి వేదమంత్ర విశేషాల చేత చక్కగా కీర్తించబడుతున్నటువంటి మహాకీర్తితో కూడిన సౌభాగ్యశాలిగా అద్భుతమైనటువంటి దివ్యమూర్తిగా సగుణ సాకారమూర్తిగా స్వయంగా పురాణాలు సెలవిచ్చినట్లుగా దేవతలు రాక్షసుల యొక్క శ్రమ ఫలితంగా ఏర్పడినటువంటి ఆ పాల సముద్రం యొక్క తరణం నుంచి ఆవిర్భవించినటువంటి మహాలక్ష్మీ స్వరూపంతో ప్రకాశించే మూర్తి స్వయంగా భగవానుని యొక్క హృదయం నుంచి మంత్రమూర్తిగా తిరుచుకనూరు పద్మ సరోవరంలో పద్మ సుందరిగా ఆవిర్భవించినటువంటి దివ్య యువతి, అద్భుతమైనటువంటి మాంగళ్యయుక్తమైనటువంటి ఆభరణ విశేషాలతో చక్కని పెండ్లి కుమార్తెగా కరుణామయిగా తాను ప్రకాశిస్తూ అనేక విధాలైనటువంటి దైన్యంతో ఏర్పడినటువంటి శ్రమ వల్ల విషమమైనటువంటి మహా అరణ్యం, దుఃఖ అరణ్యంలో పడి దిక్కుదోచకుండా ఉన్నటువంటి భక్తులు ఎవరైతే ఉన్నారో తనను ప్రార్థించినటువంటి వారిని అందరినీ కూడా అద్భుతమైనటువంటి సాక్షాత్ బ్రహ్మగారి యొక్క హృదయం నుంచి ఆవిర్భవించినటువంటి అద్భుత సుందరిగా అదిగో అనుగ్రహిస్తూ ఉన్నారు. ఆమె కరుణను పొందుదాం. గోవింద. దేవం ఘటశ్చుతేతి ఘటాచ్యుతా అగ్నిం హవ్యాయ వోఢవేంద్రాగ్ని ఇదేంద్రాగ్ని రోచనా దివః వృత్రం ఇంద్రం మహావిశ్వతః పరీతి ఇంద్రం నరః విశ్వకర్మణ్నితి విశ్వకర్మణ్ హవిషా వృధానః విశ్వకర్మణ్నితి విశ్వకర్మణ్ హవిషా వర్ధనేన అశేషజాయ క్షయం జిన్వా ప్రేతిరితి ప్రాయితి అసే ధర్మాయ ధర్మం జిన్వా అన్వితిరిత్యనో యతి అసీ దివే త్వా దివం జిన్వా సంధిరితి సంధిః అసీ అంతరిక్షాయ త్వా అంతరిక్షాం జిన్వా ప్రతిధిరితి ప్రతిధిః అసీ పృథివ్యై త్వా పృథివీం జిన్వా విష్టంభైతి విస్తంభः అసీ వృష్ట్యై వృష్టిం జిన్వా ప్రవేతి ప్రావా అసీ అహ్నే త్వా జిన్వా అణువేత్యనువా అసీ రాత్రియై త్వా రాత్రిం జిన్వా ఉషిగ అసీ వసుభ్యः త్వా వసోనే జిన్వా ప్రకేత ఇతి ప్రాకేతः అసీ రుద్రేభ్యः త్వా రుద్రాన్ జిన్వా సుదీతిరితి సో అసీ ఆదిత్యేభ్యः త్వా ఆదిత్యాన్ జిన్వా ఓజः అసీ పితృభ్య ఇతి పితృభ్యः త్వా పితॄన్ జిన్వా తంతుః ప్రజాభ్య ఇతి ప్రజాభ్యः త్వా ప్రజా ఇతి ప్రజాः జిన్వా పృతనాషాట్ అసీ పశుభ్య ఇతి పశుభ్యः త్వా పశూన్ జిన్వా రేవతే అసీ ఓషధీభ్యः త్వా ఓషధీः జిన్వా అభిజిరిత్యభిజిరే అసీ యుక్తగ్రావేతి యుక్తగ్రావా ఇంద్రాయ త్వా ఇంద్రం జిన్వా అధిపతిరిత్యధిపతిः అసీ ప్రాణాయేతి ప్రాణాయ త్వా ప్రాణమితి ప్రాణం జిన్వా యంతా అసీ అపానాయేత్యపానాయ త్వా అపానమిత్యపానం జిన్వా సర్పగతి సంసర్పः అసీ చక్షుషే త్వా చక్షుః జిన్వా వయోధా ఇతి వయోధాः అసీ శ్రోత్రాయ త్వా శ్రోత్రం జిన్వా వదతి దేవత అసీ ప్రవృదితి ప్రావృత असि संवृदिति संवृत् असि विवृतति विवृत् असि सकं रोह इति असि निरोह इति निरोहः असि प्ररोह इति प्ररोहः असि अनुरोह इत्यनुरोहः असि वसुकः असि वेषश्रिरिति वेषश्रिः असि वस्यष्टिः असि राज्ञे असि प्राचीदिके वसवः ते देवाहाधिपतय इत्यधिपतयः अग्निः हेतीना प्रतिधत्तेति प्रतिधत्ता त्रिवृति त्रिवृते त्वाः स्तोमः श्रयतो आज्यम् उक्थाम् अव्यथयते स्वप्नातो रथन्तरमिति रथन्तरं सामा प्रतिष्ठित्या इति प्रतिष्ठित्यै विराडिति विराट् असि दक्षिणादिके रुद्राः देवाः अधिपतय इत्यधिपतयः इन्द्रः हेतीना प्रतिधत्तेति प्रतिधत्ता पञ्चदश इति पञ्चदशः स्तोमः पृथिव्यां श्रयतो प्रभुगाम् उक्थाम् अव्यथयते बृहते सामा प्रतिष्ठित्या इति प्रतिष्ठित्यै सम्राडिति सम्राट् असि प्रतीचीदिके आदित्याः ते देवाः अधिपतय इत्यधिपतयः सोमः एतीनां प्रतिधत्तेति प्रतिधत्ता सप्तदश इति सप्तदशः त्वा स्तोमः पृथिव्यां श्रयतो मरुत्वदीयम् उक्थम् अव्यधयते स्वप्नातो वैरवं सामा प्रतिष्ठित्या इति प्रतिष्ठित्यै स्वराडिति स्वराट् असि उदीचीदिके विश्वे देवाहाधिपतय इत्यधिपतयः वरुणः हेतीना प्रतिधत्तेति प्रतिधत्ता एकविंश इत्येकविंशः त्वाः स्तोमः श्रयतो निष्केवल्याम् उक्थम् अव्यथयते स्वप्नातो वैराजम् सामा प्रतिष्ठित्या इति प्रतिष्ठित्यै अधिपत्नीत्यधिपत्नी असि बृहतीदिके मरुतः ते देवाः अधिपतय इत्यधिपतयः प्रतिधत्तेति प्रतिधत्ता तृणवत्रयस्त्रिकंसाविति तृणवत्रयस्त्रिकंसौ त्वा स्तोमो पृथिव्यां श्रयतामेश्वरेवाग्निमारुते इति वैश्वदेव आग्निमारुते उक्षे इति अव्यधयन्ति इति स्तभ्निता साक्वरदैवते इति साक्वर सामनि इति प्रतिष्ठित्या इति प्रतिष्ठित्यै अन्तरिक्षाय ऋषयः त्वा प्रथमजा इति प्रथमा देवेषु दिवः मात्रया वरिणा प्रथन्तो विधत्तेति विधत्ता च अयम् अधिपतिः इत्यधिपतिः च ते त्वाः सर्वे संविधानाः इति संविधानाः नाकस्य पृष्ठे स्वर्ग इति सुभागे लोके यजमानं च साधयन्तो अयं पुरा हरिकेश इति हरिकेशः सूर्यरश्मिरिति सूर्यरश्मिः तस्य रसकृत्स इति रथकृत्सः च रथौजा इति रथौजाः च सेनानि ग्रामण्यामिति सेनानि ग्रामण्यौ पुञ्जिकस्थलेति पुञ्जिकस्थला च कृतस्थला च अप्सरसौ जातुधाना इति जातुधानाः हेतिरक्षाकुंसे प्रहेतिरिति प्राहेतिः अयं दक्षिणा विश्वकर्मेति विश्वकर्मा तस्य रथस्वन इति रथ च रथे चित्र इति रथे चित्रः च सेनानि ग्रामण्यामिति सेनानि ग्रामण्यौ मेनका च सहजन्येति सहजन्या च अप्सरसौ दक्ष्णवः बसवः हेतिः पौरुषेयः प्रहेतिरिति प्राहेतिः अयं पश्चात् विश्वव्यचा इति विश्व तस्य रथप्रोत इति रथप्रोतः च असमरथ इत्यसमारथः च सेनानि ग्रामण्यामिति सेनानि। ग्रामण्योत्रं लोचन्तीति प्राप्लोचन्ति च अनुं लोचन्तीत्यनुं लोचन्ति च अप्सरसो सर्पाः व्याघ्राः प्रहेतिरिति प्रहेतिः अयम् उत्तरादित्युत्तरात् संयत्वसुरिति संयते तस्य सेनजिदिति सेनाजित् च सुषेण इति सुषेणः च सेनानि ग्रामण्या इति सेनानि ग्रामण्यो विश्वाजी च घृताजी च अप्सरसो आपः वातः प्रहेतिः अयम् उपरि अर्वाग्वसुरित्यर्वाग् वसुः तस्य दार्क्ष्या च अरिष्टनेमिरित्यरिष्ट च सेनानि ग्रामण्यामिति सेनानि ग्रामण्यो उर्वशी च उत्पतित्यरिति पूर्व चिद्धिः च अप्सरसौ विद्युदिति विद्युत् हेतिः अवस्तोऽन्नित्यवा प्रहेतिरिति प्राहेतिः तेभ्यः नमः ते नः मृडयन्तु ते विस्महायः च नः त्वेष्टितं महाजम्भे दधामि आयोः त्वा साधयामि अवतः छायायां नमः समुद्राय नमः समुद्रस्य चक्षसे परमेष्ठी त्वा साधयतो दिवः पृष्ठे व्यचस्वतीं प्रथस्वतीं विभौमतीमिति विभौमतीं प्रभौमतीमिति प्र भूमिति परिभौमतीमिति परिभौमतीं दिवं यच्छा दिवं त्रिगुणा दिवं मा विश्वस्मै प्राणायेति प्राणाय व्यानायेति वि अनाय उदानायेत्युत अनाय प्रतिष्ठाया इति प्रतिष्ठायै चरित्राया सूर्यात्माभीतिपातो सस्या छत्तिषा अन्तमेनेतिषां तमेन तया देवतया अङ्गिरस्वते ध्रुवा सीता नायवसे अविष्यान् यदा महः संवरणादिति संवरणाद् व्यस्थादिति वि अस्वाद् आद् अस्यावातः अन्विति सोजिः अधर्मात् प्रजनं कृष्णम् अस्ति दिवः ककुदेवतिः पृथिव्याः अयम् अपां रेतागुंसि जिन्वति त्वाम् अग्ने पुष्करात् अधीति अथर्वानिर्ति मूर्ध्नः विश्वस्य आघतः अयम् अग्निः सहस्रिणः सतिनः पतिः मूर्धा कविः रयिणा भुवः यज्ञस्य रजसा च नेता सजसे शिवाभिः दिवि मूर्धानं दधिषे सुवर्षामिति सुवहासा जिह्वाम् अग्ने चकृषे हव्यवाहमिति हव्या अहम् अबोधि अग्निः समिधेति समिधा जनानाम् आयत्सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानामभक्त्यस्तपन्नभितपन्ने रोचनो रोचमानः शोभन शोभमानः कल्याणाः। Thank you. కలకల నవ్వుతోడ కలికి చూపులతోడ కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసిని అలమేలు మంగ కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసిని అలమేలు మంగ కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసిని అలమేలు మంగా. బోనమింటిలోన నుండి పొద్దు పొద్దు హరికి సేనగా వింత చవులు సేయించి బోనమింటిలోన నుండి పొద్దు పొద్దు హరికి సేనగా వింత చవులు సేయించి వడ్డించేనంత తగకీలు గంటు తోడ ఆని పట్టి కాచుకున్నది అలమేలు మంగ తానే వడ్డించేనంత తగకీలు గంటు తోడ ఆని పట్టి కాచుకున్నది అలమేలు మంగ కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసిని అలమేలు మంగ కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసిని అలమేలు మంగా. పైడి పీట మీద చక్కగా కూర్చుండి పరిచారకులతో పెక్కు సొమ్ములు నించుక పెద్ద పైడి పీట మీద చక్కగా కూర్చుండి పరిచారకులతో ఉప్పు మీర పనులెల్ల ఊడిగాల వారి చేత అక్కరతో చేయించిని అలమేలు మంగ ఉక్కు మీర పనులెల్ల ఊడిగాల వారి చేత అక్కరతో చేయించిని అలమేలు మంగ కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసిని అలమేలు మంగ కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసిని అలమేలు మంగా. శ్రీ వెంకటపతికి చేసురటి విసరుతా వారి తన చేలుల వడ్డించుమని శ్రీ వెంకటపతికి చేసురటి విసరుతా వారి తన చేలుల వడ్డించుమని దేవుడు తన చేయి వట్టి తీయగా పొత్తున నుండి ఆ విధానారగిల్చెను అలమేలు మంగ దేవుడు తన చేయి వట్టి. తీయగా పొత్తున నుండి ఆ విధానాగించెను అలమేలు మంగా కలకల నవ్వుతోడ కలికి చూపులతోడ అలబలములు చేసిని అలమేలు మంగా కలకల నవ్వుతోడ కలికి చూపులతోడ అలబల ओम प्रतीति धेनुम् इव आयतीमित्यायतीम् उषासं यक्वाः इव प्रेतिभयाम् उज्जिहाना इत्युत जिहादाः प्रेतिभानवः श्रतेनाकम् अच्छा अवोचामा कवये मेध्यायावचः मन्दारो भाजा वृष्णे एकविष्टिनः नमसा सोमम् अग्नौ दिवि इव रुक्माम् उर्व्यञ्जम् अस्येते जनस्य गोपा इति गोपाः अजनिष्टा जागृभिः अग्निः सुदक्ष इति सुदक्षः सुविताय नव्यसे घृतप्रतीक इति घृता प्रतीकः हता दिविस्पृशेति दिवि स्पृशा आद्युमदिति द्युमदिर्वीति भाति भरतेभ्यः सुषिताम् अग्नेः अङ्गिरसः यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा। ఎంత రాజసమో చూపేవి ఏదోట చింతలని మమ్మును చిమ్మిరేతురా. ఎంత రాజసము చూపే వీకే ఎదుట ఎంతలనే మమ్మును చిమ్మిరేతురా. ఎంత రాజసము చూపే వీకే ఎదుట. కొండలెక్కి నీకు చనుగొండలు చూపి మారు కొండపై నుండిన నీకు కోమలి. కొండలెక్కి నీకు చనుకొండలు చూపి మారు కొండపై నుండిన నీకు కోమలి. రెండు చేతులు జాచి కూరిమి నందు కొనరాదా. రెండు చేతులు జాచి కూరిమి నందు కొనరాదా. అండనున్నలకి మమ్మనలయింతోరా. అండనున్నలకి మమ్మనలయింతురా. అండనున్నలకి మమ్మనలయింతురా. ఎంత రాజసమో చూపేవికి ఎదుట చింతలని మమ్మును చిమ్మిరేతురా. పండుండి నీకు మోవి పండు చూపి ఎలయించి పండు వెన్నెల బయట పడతీ. పండుండి నీకు మోవి పండు చూపి ఎలయించి ఆ. ఆ.